अध श्री अय्यप्प अष्टोत्तरशतनामावली ॐ महाशास्त्रे नमः ॐ महादेवाय नमः ॐ महादेवसुताय नमः ॐ अव्ययाय नमः ॐ लोककर्त्रे नमः ॐ लोकभर्त्रे नमः ॐ लोकहर्त्रे नमः ॐ परात्पराय नमः ॐ त्रिलोकरक्षकाय नमः ॐ धन्विने नमः ॐ तपस्विने नमः ॐ भूतसैनिकाय नमः ॐ मन्त्रवेदिने नमः ॐ महावेदिने नमः ॐ मारुताय नमः Merci. ॐ जगदीश्वराय नमः ॐ लोकाध्यक्षाय नमः ॐ अग्रण्ये नमः ॐ श्रीमते नमः ॐ अप्रमेयपराक्रमाय नमः ॐ सिंहारूढाय नमः ॐ गजारूढाय नमः ॐ हयारूढाय नमः ॐ महेश्वराय नमः ॐ नानाशस्त्रधराय नमः ॐ अनर्घाय नमः ॐ नाना विद्याविशारदाय नमः ॐ नानारूपधराय नमः ॐ वीराय नमः ॐ नानाप्राणिनिषेविताय नमः ॐ भूतेशाय नमः ॐ भूतिदाय नमः ॐ भृत्याय नमः ॐ भुजङ्गाभरणोत्तमाय नमः ॐ इक्षुधन्विने नमः ॐ पुष्पबाणाय नमः ॐ महारूपाय नमः ॐ महाप्रभवे नमः ॐ मायादेवीसुताय नमः ॐ मान्याय नमः ॐ महानीताय नमः महागुणाय नमः ॐ महाशैवाय नमः ॐ महारुद्राय नमः ॐ वैष्णवाय नमः ॐ विष्णुपूजकाय नमः ॐ विघ्नेशाय नमः ॐ वीरभद्रेशाय नमः ॐ भैरवाय नमः ॐ षण्मुखध्रुवाय नमः ॐ मेरुशृङ्गसमासीनाय नमः ॐ मुनिसङ्घनिषेविताय नमः ॐ देवाय नमः ॐ भद्राय नमः ॐ जगन्नाथाय नमः ॐ गणनाथाय नमः ॐ गणेश्वराय नमः ॐ महायोगिने नमः ॐ महामायिने नमः ॐ महाज्ञानिने नमः ॐ महास्थिराय नमः ॐ देवशास्त्रे नमः ॐ भूतशास्त्रे नमः ॐ भीमहासपराक्रमाय नमः ॐ नागहाराय नमः ॐ नागकेशाय नमः ॐ व्योमकेशाय नमः ॐ सनातनाय नमः ॐ सगुणाय नमः ॐ निर्गुणाय नमः ॐ नित्याय नमः ॐ नित्यतृप्ताय नमः ॐ निराश्रयाय नमः ॐ लोकाश्रयाय नमः ॐ गणाधीशाय नमः ॐ चतुष्षष्टिकलामयाय नमः ॐ मृग्यजुस्सामरूपिणे नमः ॐ मल्लकासुरभञ्जनाय नमः ॐ त्रिमूर्तये नमः ॐ त्रिमूर्तये नमः ॐ दैत्यमथनाय नमः ॐ प्रकृतये नमः ॐ पुरुषोत्तमाय नमः ॐ कालज्ञानिने नमः ॐ महाज्ञानिने नमः ॐ कामदाय नमः ॐ कमलेक्षणाय नमः ॐ कल्पवृक्षाय नमः ॐ महावृक्षाय नमः ॐ विद्यावृक्षाय नमः ॐ विभूतिदाय नमः ॐ संसारतापविच्छेत्रे नमः ॐ पशुलोकभयङ्कराय नमः ॐ रोगहंत्रे नमः ॐ प्राणदात्रे नमः ॐ परगर्वविभञ्जनाय नमः ॐ सर्वशास्त्रार्धतत्त्वज्ञाय नमः ॐ नीतिमते नमः ॐ पापभञ्जनाय नमः ॐ पुष्कलापूर्णसंयुक्ताय नमः ॐ परमात्माय नमः ॐ सताङ्गतये नमः ॐ अनन्तादित्यसङ्काशाय नमः ॐ सुब्रह्मण्यानुजाय नमः ॐ बलिने नमः ॐ भक्तानुकम्पिने नमः ॐ देवेशाय नमः ॐ भगवते नमः ॐ भक्तवत्सलाय नमः इति श्री अय्यप्प अष्टोत्तरशतनामावली सम्पूर्णम्